25வது தசகம் நரசிம்மாவதாரம். स्तम्भे घट्टयतो हिरण्यकशिपो कर्णौ समाचूर्णयन् आकूर्णज्जगदण्ड कुण्डगुहरो घोरस्तवाभूर्द्रवः। श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाभ्यसृतं कम्पः कश्चन सम्भवात चरितोऽभ्यं भोज पूर्विष्टिरात्. श्री नरसिंहावतार श्लोकम्. दैत्ये दिक्षु विसृष्टचक्षुषीमः सम्भ्रमणि स्तम्भतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो। किं किं भीषणम् एतत् अद्भुतमिति व्युत्क्रान्तचित्ते सुरे विस्फुर्जन् तवरोग्ररोमविकसत् वर्ष्मा समाब्जुम्भृताः। तप्तः स्वर्णसवर्णकूर्णत् अधिरूक्षाशं चटारकेशर प्रत्योत्कम्बप्रनिकुम्बित रम्बहं जीयात्तवेतं वपुः। व्याप्तव्याप्तमहातरीसकमुखं खड्गोग्रवल्गन्महां जिह्वा निर्गमदृश्यमानसुमः दंष्ट्रायुगोट्टामरम्। उत्सर्पत्वलीभङ्गभीषणहनु ह्रयस्व सत्तवीयस्तर ग्रीवं बीवरतोत्तोद्गत नखक्रूरांसु दूरोर्पणम्। व्यामोल्लङ्घीकनाकनोपम गणः प्रत्वादनिर्वापित स्पर्धारुप्रकरं नमामि भवतस्तं नारसिंहं वपुः। नूनं विष्णुरयं निहन्तमुमं यमुमिति भ्राम्य कथाभीषणं दैत्येन्द्रं समुपाद्रवन्तं अधृताः दोर्भ्यां मृदुभ्याममुं। वीरो निर्गलिकतो कट्कफलके गृह्णन् विचित्रश्रमान् व्यावृण्वस् पुनरपापात भुवन क्रासोद्यतं त्वामहो। भ्राम्यन्तं तिथिजातमं पुनरपि प्रोत्गृह्य दोर्भ्यां जवात् द्वारे तोरुयुगे निपात्य नकरात् व्युत्काय वक्षो भुवि। निर्बिन्दन् अतिगर्भनिर्भरकलत् रक्ताम्बुपत्तोत्सवं पायं पायमुदैरय बहुजगत्संहारि सिंहारवान्। त्यक्त्वा तं हतमासुरक्तलहरी सिक्तोन्नमत्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं सास्वाद्यमाने त्वयि। भ्राम्यद्भूमिविकम्पिताम्बुदिकुलं व्यालोलशैलोत्करं प्रोत्सर्पकचरं चराचरमहो तुस्तामवस्थां ततो। तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरं त्वां मध्ये सपम् इत्तरोषि उषितं दुर्वारकुर्वारवम्। अभ्येतुं न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे सर्वविरिञ्च वासवमुखाः प्रत्येकम् अस्तोषत। भूयोऽभ्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्य भये कारुण्यपाराकुलः। शान्तस्त्वं करमस्य मूर्तिसमतां स्तोत्रैस्तोत्यकातय तस्यात् कामतियोऽपि ते नितवरं लोकाय चानुग्रहम्। एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयापिता सृज्यन्तः स्फुटगीतसर्वमहिमन्। अद्यन्तसुप्ता कृते तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्कयेत्। प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि मां। प्रह्लादप्रिय हे मरुत्पुरपते सर्वामयात् पाहि माम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द।